11 मुखी हनुमान जी का यह वज्र वेग महामंत्र बजाकर सुनते ही भूत प्रेत और आपका शत्रु जान बचाकर भागेगा और टोना टोटका तुरंत खत्म हो जाएगा। क्योंकि कई बार हमें ऐसा लगता है जैसे हमारे चारों ओर कोई अदृश्य शक्ति जाल बुन रही है। रात में डरावने स्वप्न, दिन में रुकावटें, अपनों का बदल जाना और बिना कारण बीमारियों का आना, ये सब संकेत हैं कि कोई अदृश्य शक्ति या दुष्ट शत्रु टोना टोटका या तांत्रिक बंधन में बांधने का प्रयास कर रहा है। लेकिन जो व्यक्ति सच्चे भाव से 11 मुखी हनुमान जी की शरण में आता है, वो इस संसार के किसी भी काले फंदे में नहीं फंसता है भक्तों। क्योंकि 11 मुखों वाले वज्रदेही हनुमान केवल रक्षक ही नहीं, वो प्रहार करता भी हैं। आज आप जिस मंत्र का उच्चारण पाठ सुनने जा रहे हैं वह कोई सामान्य मंत्र नहीं है, बल्कि यह एक वज्र वेग महामंत्र है जो ज्वालामुखी की तरह फूटता है और जिस दिशा में इसकी ध्वनि पहुंचती है वहां से भूत प्रेत पिशाच और शत्रु जान बचाकर भागते हैं। अगर कोई तांत्रिक तंत्र विद्या के बुरे प्रभावों से आपको रोकने का प्रयास कर रहे हैं, यदि कोई शत्रु आपके ऊपर काले कर्म चला रहा है, तो यह मंत्र उसे उसी क्षण उसके कर्मों का फल दे देगा जिस क्षण आपने इसे श्रद्धा से सुनना प्रारंभ किया भक्तों। क्योंकि इसमें हनुमान जी का कपाल मालाधारी विकट त्रिनेत्रधारी रूप समाहित है, जिनकी आंखों से अग्नि निकलती है और जिनके हाथों में चक्र और गदा तांडव करते हैं। वो तंत्र पीठ पर विराजमान होकर दुष्ट शत्रु समेत प्रेतों की पूरी सेना को चूर्ण कर देते हैं। शत्रु चाहे जितना भी बलवान हो, जब यह मंत्र बजता है तो उसका मनोबल टूट जाता है, टोना टोटका राख हो जाता है और उसकी आत्मा तक कांपने लगती है भक्तों। अगर आप वाकई शांति और सुरक्षा चाहते हैं तो 11 मुखी हनुमान जी का ध्यान करके इस मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार अवश्य सुने। हनुमान जी आपको न केवल बाहरी शत्रुओं से बचाएंगे, बल्कि आपके भीतर के भय को भी समाप्त करके आपकी सभी मनोकामनाओं की पूर्ति शीघ्र करेंगे भक्तों। सच्ची श्रद्धा भाव से पूरा श्रवण करें। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा।
कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा
कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा
कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा।
कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा
कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा।
कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम् ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा
कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा।
कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालम् महावेगम् विकटास्यमतिर्लोचनम् चक्रपाणिम् गदाहस्तम् रक्तवर्णम् भयावहम् तन्त्रपीठम् भूतनाथम् प्रेतसङ्घविनाशकम् छिन्धे छिन्धे रिपुम् घोरान् हनुमन् ज्वालरूपधृतम्। ॐ क्लीं हुरुम् ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा।
कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा।
कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा। कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमज्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा।
कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा कपालमालं महावेगं विकटास्यमतिर्लोचनं चक्रपाणिं गदाहस्तं रक्तवर्णं भयावहं तन्त्रपीठं भूतनाथं प्रेतसङ्घविनाशकं छिन्धे छिन्धे रिपुं घोरान् हनुमन्ज्वालरूपधृतम् ॐ क्लीं हुरुं ऐं वज्र हनुमते एकादशमुखरूपिणे सर्वशत्रुसंहारणाय तन्त्रविघ्नहराय प्रेतदर्पदमनाय स्वाहा अगर आप इस मंत्र के प्रभाव से अपना जीवन हमेशा के लिए खुशहाल बनाना चाहते हैं तो आप चिंता से मुक्त होकर सही कर्म करते रहें और जब भी मौका मिले इस मंत्र उच्चारण पाठ को 11 से 108 दिन तक रोज एक बार पूरा सुनें। मंत्र को लाइक करें, शेयर करें और चैनल को सब्सक्राइब करके इस दरबार की घंटी को एक बार जरूर बजाएं। भक्तों, हनुमान जी आपको हमेशा खुशहाल और सुरक्षित रखेंगे।